अकृतव्यूहाः पाणिनीयाः इति इयं परिभाषा सिद्धान्तकौमुद्याम् एकया रीत्या व्याख्याता। नागेशेन शेखरे अन्यथा तस्या अर्थ उक्तः। अर्थद्वयम् अत्र वदामि। पाणिनीयैः व्यूहो न कृतः। पाणिनीयाः व्यूहं न कुर्वन्ति। तत्र व्यूहशब्दस्य विशिष्टः ऊहः तर्कः एवं तत्र निमित्तविनाशेऽपि नैमित्तिकं तिष्ठति इति विशिष्टमूहं पाणिनीयाः न कुर्वन्ति इत्येवं तत्र दीक्षितैः उक्तः अर्थः। व्यूहशब्दस्य विशिष्टः ऊहः इति अर्थः तत्र दीक्षितैरुक्तः। नागेशेन तमर्थम् अनूद्य व्यूहो नाम अन्तरङ्गशास्त्रं बहिरङ्ग अपोहनरूपत्वादिति नागेशो विवृणोति। तथा च व्यूहति अपोहति इति तत्र व्यूहः इति कश्चित् अन्येव अर्थः नागेशेन प्रतिपादितः। तथा च ततो अस्माभिरेवं स्वीकर्तुं शक्यते। सम्प्रदाये ये शब्दाः सन्ति तेषां स्वाच्छन्द्येन अर्थः वर्णयितुं शक्यते। तत्र स्वाच्छन्द्येन इति न, यदि प्रमाणम् अस्ति लक्ष्ये च तत् सङ्गच्छते तर्हि तादृशोऽपि अर्थः तादृशी अपि अर्थकल्पना तत्र उचिता इति ततो ज्ञातुं शक्यते। इयं परिभाषा अकृतव्यूहाः पाणिनीयाः इति अस्याः परिभाषायाः स्वरूपं तत्र उपलभ्यते। क्वचित् अकृतव्यूहाः पाणिनीयाः कृतमपि कार्यं निवर्तयन्ति इति तत्र समग्रं स्वरूपमस्याः परिभाषायाः एवं भवति इत्यपि उपलभ्यते। अकृतव्यूहाः पाणिनीयाः इति एका परिभाषा, कृतमपि कार्यं निवर्तयन्ति इति अन्यैव परिभाषा इति वदन्तोऽपि सन्ति। एतत् सर्वं पर्यालोच्य किञ्चित् अत्र उच्यते मया। व्याडिकृतं परिभाषासूचनम् इति कश्चित् ग्रन्थो वर्तते। वस्तुतः परिभाषाविषये तदेव आदिमो ग्रन्थः। पाणिनिव्याकरणे अत्यन्तं प्राचीनतमः ग्रन्थः परिभाषासूचनं भवति। अथातः परिभाषासूचनं व्याख्यास्यामः इत्येवम् असौ ग्रन्थः आरभ्यते। तत्र व्यूहशब्दस्य व्यूहो रचना इति स्पष्टम् अर्थः उक्तः। तमर्थं परित्यज्य तदनन्तरव्याख्यातृभिः कुतो वा तत्र विशिष्टः ऊहः विशिष्टस्तर्कः इत्येवम् परिकल्पितः। एवं नागेशभट्टेनापि अपोहनरूपत्वात् व्यूहः अन्तरङ्गशास्त्रम् इत्येवम् अन्यः कश्चित् नूतनोऽर्थः कथं तत्र स्वीकृतः इति तत्र चिन्ता उदेति मम। व्यूहो रचना इति व्याडिकृतः अर्थः सम्यक् च लगति। तस्य अर्थस्य परिग्रहे तत्र सम्यगेव तत्र इष्टं सिद्ध्यति इति च दृष्टं मया। अकृतव्यूहाः पाणिनीयाः कृतमपि कार्यं निवर्तयन्ति इति इयमेव तत्र पङ्क्तिः परिभाषायाः स्वरूपम्। अकृतव्यूहाः पाणिनीयाः इत्येतावता परिभाषा न समाप्ता भवति। कृतमपि कार्यं निवर्तयन्ति इत्येतदपि अपेक्षितं। तथा च तावदेव वाक्यं तत्र परिभाषा। इदानीं तत्र रचना इति व्याडिकृतमर्थं व्याडिना उक्तमर्थं स्वीकृत्य परिभाषार्थः कः भवति इत्यपि तत्र ईषद् विवृणोमि। पाणिनीयाः व्यूहं न कुर्वन्ति इति खलु अकृतव्यूहाः पाणिनीयाः। पाणिनिव्याकरणं पाणिनिसूत्राणि अवलम्ब्य ये प्रक्रियां कुर्वन्ति ते पाणिनीयाः। तैः व्यूहो न कृतः। ते व्यूहं न कुर्वन्ति, रचनां न कुर्वन्ति। का नाम रचना इति चेत् तत्र प्रक्रियार्थम् अस्माभिः तस्य पदस्य निष्पत्त्यर्थम् अस्माभिः तत्र प्रकृतिः प्रत्ययाः इत्येवं तत्र अवस्थाप्यन्ते। प्रकृतिप्रत्ययाः अवस्थाप्यन्ते। यथा इदानीं भवति इति रूपस्य सिद्ध्यर्थं भू
इति धातुः, ततः परत्र तिप्, एवं मध्ये विकरणः शप्, भू शप् तिप् इत्येवं तत्र प्रकृतिप्रत्ययाः अवस्थाप्यन्ते। पदस्य निष्पत्तिः यैः प्रकृतिप्रत्ययादेश आगमैः भवति। तेषां प्रकृतिप्रत्यय आगम आदेशानां तत्र यथावद् अवस्थापनं रचना। यथावद् अवस्थापनं नाम इदानीं भूधातुः तत्र प्रक्रिया सोपानानि भवन्ति चेत् प्रथमसोपाने भू इति धातुः, द्वितीयसोपाने भू लट् इति भवति, तृतीयसोपाने भू तिप् इति भवति, चतुर्थसोपाने एव तत्र मध्ये विकरणस्य प्रवेशो भवति, भू शप् तिप्। इदानीं पञ्चमे सोपाने शपं निमित्तीकृत्य भू इत्यत्र गुणः, अथवा भू तिप्पु इत्यवस्थायामेव तिपन् निमित्तीकृत्य तत्र गुणः इत्येवं तत्र तत्तत् सोपाने तत्तत् सूत्रस्य प्रवृत्तिः तत्र आविर्भवति। एवं न रचना नाम इदानीम् आदावेव तत्तन्निमित्तम् अवलम्ब्य नैमित्तिकं न कर्तव्यं, किन्तु यावतां शब्दानां नाम निष्पन्ने साधुशब्दे इदानीं भवति इत्यत्र ये शब्दाः दृश्यन्ते, भू शप् तिप् इति त्रयः तत्र विद्यन्ते, तेषां प्रथममेव अवस्थापनं कर्तव्यं, नाम पदसंस्कारपक्षः इति। पदसंस्कारपक्षो नाम पदसंज्ञोत्पत्तिपर्यन्तम् अपेक्षितानां शब्दानां यथावद् अवस्थापनं रचना भवति। तां रचनां कृत्वैव तत्र प्रक्रिया आरम्भणीया इति कृतव्यूहाः पाणिनीयाः। ते कृतव्यूहाः ये पदसंज्ञोत्पत्तिपर्यन्तम् अपेक्षितान् प्रकृतिप्रत्ययान् अवस्थाप्य ये प्रक्रियां तत्र कुर्वन्ति, तावत्पर्यन्तं तत्र सोपानानि न कल्पयन्ति, ते कृतव्यूहाः भवन्ति। ते केचन। ये च अकृतव्यूहाः भवन्ति, नाम ये तत्र तत्तत् सोपाने एव तत्तत् सूत्रप्रवृत्तिसम्भवे तत्र कार्यं कुर्वन्ति। यथा भू तिप् इत्यवस्थायामेव गुणः कर्तुं शक्यते वा इति ते परिशीलयन्ति। एवं परिशील्य एकैकस्मिन् सोपाने यावत् कर्तुं शक्यते तत्सर्वं कृत्वा नाम क्रमिकमन्वाख्यानम् इति उच्यते। एवञ्च अकृतव्यूहः नाम क्रमिकान्वाख्यानं परिगृह्णन्तः पाणिनीयाः कृतमपि कार्यं निवर्तयन्ति इति तत्र वक्तव्यं। तैः कृतमपि कार्यं पश्चात् निवर्तनीयं आपतति इत्यर्थः। अन्यथा यथा सेदुषः इति रूपस्य प्रक्रियां पश्यन्तु, तत्र सेदुषः इति पदं तत्र शस् इति द्वितीय बहुवचनप्रत्योत्पत्तिपर्यन्तं तत्र रचना कर्तव्या। सद् क्वसु शस् इति त्रयाणां तत्र शब्दानाम् अवस्थापने कृते इदानीं तत्र प्रक्रिया आरभ्यते चेत् न कोऽपि क्लेशः। परन्तु यदि सद् लिटः कोसुः कोसुं निमित्तीकृत्य यत् कर्तव्यं तत् क्रियते, द्वित्वम् अभ्यासकार्ये तत् सर्वं कृत्वा सेदि वस् इति तत्र प्रातिपदिकं निष्पन्नं, तदनु यदि तत्र शस्प्रत्ययः उत्पाद्यते तदानीं कृतमपि इडागमं तत्र निवर्तयेयुः इति कृतमपि कार्यं निवर्तयन्ति इति उत्तरांशोऽपि तत्र अपेक्षितः। अकृतव्यूहाः पाणिनीयाः इति पूर्वांशः। एकस्याः परिभाषायाः पूर्वखण्डः कृतमपि कार्यं निवर्तयन्ति इति उत्तरखण्डः। एवं तत्र खण्डद्वयविशिष्टा इयं परिभाषा इति इतोपि तत्र एतद्विषये वक्तव्यमस्ति। तत्र साम्प्रतम् अत्र अवस्थापयामि। अयम् अवसरः आनन्दाय कल्पितः इति विज्ञाप्य विरमामि। नमस्कारः।